नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतं। मङ्गलश्लोकेन आरम्भः। अस्माकं पठनं बालकाण्डं पञ्चचत्वारिंशः सर्गः। अद्य गतवर्गे चतुश्चत्वारिंशः सर्गः आसीत् पठने। मङ्गलश्लोकः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। कौसल्या प्रजा राम पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम्। उत्तिष्ठ उत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाजनिशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा मा निषादप्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम् न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामेण कथा लोकेषु प्रचरिष्यति यावद् रामस्य च कथा त्वत्कृता प्रचरिष्यति तावदूर्ध्वमदश्च त्वं मल्लोकेषु निवत्स्यसि सूर्यस्यापि भवेत् सूर्यो अग्नेरग्निः प्रभोः प्रभुः श्रिया श्रीश्च भवेदग्र्या कीर्त्या कीर्तिक्षमा क्षमा दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य के ह्यगुणा देवि वने वाप्यथवा पुरे। अद्य गतवर्गे वयम् अत्र पठन्तः आस्म। नाम भगीरथः गङ्गावतरणं दुष्करं कार्यं सम्प्राप्य इदानीं कृतोदकः शुचिराजा स्वपुरं प्रविवेशः समृद्धार्थः नरश्रेष्ठ स्वराज्यं प्रशासति। प्रमोद च लोकः तं रूपमासाद्य राघव नष्टशोकः समृद्धार्थः बभूव विगतज्वरः। नष्टशोकः पूर्वं पैतामहः शोकमासीत् कथं तेषां स्वर्गप्राप्तिः। शोकः नष्टः इदानीं न चिन्ता किमपि नास्ति इदानीम् अतः विगतज्वरः। एषः इत्युक्ते विस्तरः। अभिहितः इत्युक्ते उक्तः। अभिधानम् इत्युक्ते नामकरणम्। अभिधानं वचनं नामवचनम् इत्यादि। एवं गङ्गायाः विस्तरः एषः मया अभिहितः इत्युक्ते विश्वामित्रेण अभिहितः हे राम इति वदति। स्वस्ति प्राप्नुहि भद्रं ते सन्ध्याकालो अतिवर्तते। स्वस्ति प्राप्तिः आशीर्वचनम् उक्त्वा भद्रं ते इति उक्त्वा सन्ध्याकालो अतिवर्तते। धन्यं यशस्यम् आयुष्यं पुत्र्यं स्वर्ग्यम् अथापि च यः श्रावयति विप्रेषु क्षत्रियेषु इतरेषु च प्रीयन्ते पितरस्तस्य प्रीयन्ते दैवतानि च। केवलं श्रावणेन अपि अस्माकं पूर्वजाः अपि दैवताः अपि इदम् आख्यानं श्रुत्वा प्रीयन्ते प्रीतिं प्राप्नुवन्ति इति प्रीयन्ते। इदम् आख्यानम् आयुष्यमपि श्रवणेन आख्यानं गङ्गावतरणं शुभम् अत्यन्तं शुभदायकम् इति। यः शृणोति च काकुत्स्थः सर्वान् कामान् अवाप्नुयात्
सर्वे पापाः प्रणश्यन्ति आयुः कीर्तिश्च वर्धते इति गङ्गावतरणकथस्य फलश्रुतिः वर्तते। इदानीं 45 सर्गः अत्र संक्षेपेण अत्र वर्तते। यदि भवन्तः ज्ञातुम् इच्छन्ति किम् अस्ति 45 सर्गे इति, पूर्वं 44 सर्गे भुवि यावत् कालं सागरजलं तावत् दिवि तु त्वत् दिवि त्वत् पितामहाः सन्तु इति, देवलोके पितामहाः सन्तु इति आशीर्वचनम्। अथ च त्वत्कृत नाम्ना एव अस्य व्यवहारे बोधनम् इति ब्रह्मणा दत्त आशीः, आशी नाम आशीर्वचनम्। राज्ञा तत्रैव सलिलक्रिया कृता इति गङ्गावर्णनम् इति अस्ति अत्र। य इदं गङ्गावर्णनं शृणोति श्रावयति च स सर्वान् कामान् आप्नुयात् इति फलकथं च रामचन्द्र विश्वामित्रयोः संवादः। इदानीम् अग्रे किं भवति पश्यामः। अत्र रामस्य कस्य इयं विशालापुरी इति प्रश्नः, इति विश्वामित्रं प्रति प्रश्नः। विशालवैभवं कथयतः शक्रस्य सकाशात् यत् श्रुतं विश्वामित्रेण तस्य कथनं। शक्रस्य नाम इन्द्रस्य विशालवैभवं। प्रश्नस्य उत्तररूपेण दितेः अदितेश्च कथावर्णनम् अस्ति अत्र। अत्रैव क्षीरमन्थनम् अस्ति। क्षीरोदमन्थनवर्णनं। तत्र भवन्तः जानन्ति क्षीरमन्थनेन हालाहलविषोत्पादनं प्रथमं भवति। सम्पूर्ण पुनः यदा अमृतम् उद्भवति तदा युद्धं भवति, तेन कुलक्षयः भवति। इत्युक्ते सम्पूर्णजगन्नाशवर्णनमेव तत्र वर्तते। देवप्रार्थनया विष्णोः अवतरणं, हरकृतं हालाहलविषप्रशानं, शम्भुना कृतं विषप्राशनं, पुरुषोत्तमकृतमन्थनेन देवदानवादीनाम् उत्पत्तिवर्णनं, दैतेय आदित्ययोः युद्धं, तत्र दैत्या अपजयः, दितिः दुःखिता भवति, दितेः पुत्राः अपजयं प्राप्नुवन्ति, मृताः अपि भवन्ति इति कारणात् दितिः दुःखिता भवति। काश्यपं मारीचं, काश्यपः इति नाम, तस्यापि मारीचः इति नाम अस्ति। याचते दितिः, किं याचते? शक्रहन्ता पुत्रः भवतु इति याचते। वर्षसहस्रान्ते शुचित्वे स्यात् एतत्, वर्षसहस्र अन्ते शुचित्वे एतत् भवितुमर्हति इति आचख्यौ मारीचः काश्यपः। अथ च अग्रे किं भवति इति वयम् अत्र पश्यामः रामेण। एवम् अद्य किञ्चित् क्षीरमन्थनमपि अस्ति। तर्हि अग्रे विश्वामित्रवचः श्रुत्वा राघवः सह लक्ष्मणः विस्मयं परमं गत्वा विश्वामित्रमथाब्रवीत्। विश्वामित्रवचः श्रुत्वा इत्युक्ते सम्पूर्णविस्तारेण यत् गङ्गा अवतरणकथां तत् श्रुत्वा, विश्वामित्रवचनं श्रुत्वा राघवः स लक्ष्मणः इत्युक्ते रामः लक्ष्मणेन सह विस्मयं परमं विस्मयं गच्छति स्म। विश्वामित्रम् अथ अब्रवीत्। अथ विश्वामित्रवचः श्रुत्वा रामः किम् अब्रवीत्? अत्यद्भुतम् इदं ब्रह्मन्
कथितं परमं त्वया इति वदति। पश्यन्तु कियत् सरलम् अस्ति संस्कृतं, सम्भाषणार्थमपि अस्माकम् उपयोगं भवति। अत्यद्भुतम् इदं कथितं परमं त्वया हे ब्रह्मन्, गंगा अवतरणं पुण्यं, सागरस्य अपि पूरणं, सागरस्यापि पूरणं, शुष्कम् आसीत् पूर्वम्, इदानीं पूरणं, क्षणभूता इव नौ रात्रिः। आवयोः रात्रिः कथम् आसीत् इत्युक्ते सम्पूर्णरात्रिः क्षणभूता इव संवृत्ता। इयं रात्रिः कथं संवृत्ता, कथं यापिता आवयोः रामलक्ष्मणयोः इत्युक्ते क्षणभूता इव रात्रिः गाता इति अर्थः। किमर्थम् इति चेत् इमां कथां चिन्तयतः सर्वां कथां पुनः पुनः चिन्तनेन रात्रिः सर्वा क्षणभूता इव संवृत्ता इति वदति। अत्रापि भावप्रकटनं सौन्दर्यम् अस्ति। अत्र निखिलेन इत्युक्ते अविशेषेण सम्पूर्णम् इति कथा, कथां तव कथाम् इमां सर्वां चिन्तयतः निखिलेन अविशेषेण सम्पूर्णेन तस्य सा शर्वरी रात्रिः, सर्वा सा रात्रिः मम सौमित्रिणा सह गच्छति चिन्तयानस्य विश्वामित्र कथां शुभाम् इति वदति। ततः प्रभाते विमले नाम विशुद्धे इत्युक्ते अत्यन्तं शुद्धसमये विमले विश्वामित्रं तपोधनम् उवाच राघवः वाक्यं कृतान्निकम् अरिन्दम। सर्वं प्रातःकाले यत् करणीयं भवति तत् सर्वं कृत्वा तदनन्तरम् अरिन्दमः नाम श्रीरामः किमुवाच वाक्यं प्रभाते, प्रभातसमये विश्वामित्रं किमुवाच इत्युक्ते गता भगवती रात्रिः श्रोतव्यं परमाद्भुतं, तराम सरितां श्रेष्ठां पुण्यां त्रिपथगां नदीम्। इदानीं रात्रिः गता भगवती नाम पुण्या रात्रिः गता, श्रोतव्यं परमाद्भुतं, तत् यथा श्रुतम् अद्भुतं गंगावतरणं कृतं तथा रात्रिः सम्यक् गता शुभा भगवती रात्रिः। इदानीं वयं किं कुर्मः, तराम सरितां श्रेष्ठाम् इत्युक्ते गंगा तरणम्, इदानीं ते तरन्ति, पुण्यां श्रेष्ठां पुण्यां नदीनां श्रेष्ठां गंगां पुण्यामपि त्रिपथगां त्रैलोक्यमपि गच्छति एषा एव गंगा। तद् अत्र अस्माकं समीपे एव अस्ति, एतां नदीं वयं तरामः इति वाक्यं वदति श्रीरामः। नौः एषा हि, नौः इत्युक्ते नौका, एषा नौका सुखास्तीर्णा, सम्यक् सुखास्तीर्णा इत्युक्ते कुशन् इत्यादिकं भवति, cushioned seats, cushioned places to, सम्यक् तत् नौका निर्माणमपि सम्यक् अस्ति इति अत्र वर्तते। सुखास्तीर्णा, आस्तीर्णा इत्युक्ते यत्र उपवेशनं शयनम् इत्यादिकं भवति तत् आस्तीर्णा, कार्पेटेड् इत्यादि अपि अर्थः अस्ति। पुनः अन्यत् कुशन्ड सीट्स् इत्यादिकं बेडिंग इत्यादिकम् अपि आस्तीर्णा इति अर्थः अस्ति। सुख इत्युक्ते यथा सुखं भवति तथा। एवं वयं नौः तथा अस्ति इत्युक्ते अस्माकं सुखेन तत्र गमनं भवति इति अर्थः सुखास्तीर्णा इति। सुखास्तीर्णा ऋषीणां पुण्यकर्मणाम्, एषा नौः
केषामस्ति इत्युक्ते ऋषीणां पुण्यकर्मणां सिद्धम् अत्र कार्यं नौका सिद्धा तेषामेव ऋषीणाम् इति अर्थः। भगवन्तम् इह प्राप्तं ज्ञात्वा त्वरितमागता। भगवन्तम् इह प्राप्तम् इत्युक्ते विश्वामित्र अत्र आगतवान् इति कृत्वा ते सर्वे अपि त्वरितम् आगताः। तस्य तद् वचनं श्रुत्वा राघवस्य महात्मनः सन्तारं कारयामास। सन्तारम् इत्युक्ते सम्यक् तरति सन्तारं कारयति। विश्वामित्रः अपि राघवस्य वचनं श्रुत्वा नदी तरणं कारयति। सर्षिसङ्घस्य ऋषिसङ्घेन सह इति स ऋषिभिः सह इति ऋषिसमूहेन सह इति अर्थः। सर्षिसङ्घस्य कौशिकः इत्युक्ते इदानीं राघवस्य महात्मनः ऋषिसमूहेन सह राघवः इति अर्थः अस्ति। तस्य तद् वचनं श्रुत्वा विश्वामित्रः कौशिकः किं करोति इत्युक्ते सन्तारं कारयति इति अर्थः अस्ति अस्य श्लोकस्य। उत्तरं तीरमासाद्य सम्पूज्य ऋषिगणं ततः गंगाकूले निविष्टाः ते विशालां ददृशुः पुरीं। यदा ते उत्तरं तीरं यदा प्राप्नुवन्ति, यदा तत्र गच्छन्ति ते सर्वे गंगाकूले निविष्टाः ते, तदानीं विशाला पुरी तत्र वर्तते। तां विशालां पुरीं पश्यन्ति ते सर्वे ददृशुः। ततः मुनिवरः तूर्णं जगाम, नाम गच्छति, तूर्णं गच्छति सः राघवः। राघवेन सह शीघ्रं शीघ्रं मुनिवरः गच्छति। विशालां नगरीं रम्यां इत्युक्ते सुन्दर मनोहरां नगरीं दृष्ट्वा दिव्यां स्वर्गोपमां तदा तद्दृष्ट्वा अथ रामः महाप्राज्ञः विश्वामित्रं महामुनिं पृच्छति। प्राञ्जलिः भूत्वा विनयेन विशालाम् उत्तमां पुरीं पृच्छति। कथमः राजवंशः अयं विशालायां महामुने? कथमः राजवंशः अयम् इति अस्ति। विशालायां महामुने इत्युक्ते राजवंशः कः इति अर्थः अस्ति। इत्युक्ते परम्परा अस्ति किल, बहवः राजाः सन्ति, परन्तु कश्चित् राजा पुरी निर्माणं करोति किल, तेषु सर्वेषु कः सः राजा यः विशालापुरी निर्माणं कृतवान्? बहु सुन्दरमस्ति एतत् इति अर्थः अस्ति। अतः एव कथमः इत्युक्ते यत्र बहवः भवन्ति तेषु कः इति अर्थः अस्ति। बहवः राजवंशः भवति, तत्र कथमः राजवंशः अयम् इति प्रश्नः अस्ति। महामुने श्रोतुमिच्छामि भद्रं ते परं कौतूहलं हि मे, मङ्गलं भवतु भवतः इति। एतत् गौरववचनं, परस्परगौरवं यत्र भवति तत्र भद्रं ते भवतु इति अपि वदन्ति। तस्य तद् वचनं श्रुत्वा रामस्य मुनिपुङ्गवः आख्यातुं तत् समारभते इति अर्थः। समारम्भं करोति आख्यातुं। विशालायाः पुरातनं श्रूयतां राम शक्रस्य कथां। शक्रस्य नाम इन्द्रस्य कथां शृणोतु इति वदति। कथयतः, मम कथयतः, अहं कथयन् अस्मि, मम कथयतः श्रुतां। श्रुताम् इत्युक्ते पूर्वमपि एतत् श्रुतम्। अस्मिन् देशे हि यद् वृत्तं शृणु तत्त्वेन राघव। तत्त्वेन इत्युक्ते यथातथं, यथातथं शृणोतु। पूर्वम् इदानीं कथा अत्र आरभते।
पूर्वं कृतयुगे राम दितेः पुत्राः महाबलाः अदितेः च पुत्राः महाभागाः वीर्यवन्तः सुधार्मिकाः। दितेः पुत्राः महाबलाः दितिः अदितिः इति भगिन्यौ इति मन्ये द्वौ। अदितेश्च महाभागा वीर्यवन्तः सुधार्मिकाः। ततः तेषां नरव्याघ्र बुद्धिरासीत् महात्मनां। तेषाम् इत्युक्ते पुत्राणां, दितेः पुत्राः अदितेः पुत्राः अपि, तेषां बुद्धिरासीत् महात्मनां। कीदृशी बुद्धिः? अमराः विजराश्च एव कथं स्यामः निरामयाः इति प्रश्नः। अत्र एतत् प्रश्नः, एषः प्रश्नः बहु सुन्दरमस्ति। प्रश्नः एतत् बहु सुन्दरः अस्ति। कथम् अमराः स्यामः इत्युक्ते वयं कथम् अमराः भवेम इति अर्थः। अमराः इत्युक्ते मृत्युः येषां नास्ति तथा, इत्युक्ते निरन्तरं जीवामः इति। विजराः इत्युक्ते जरा, जरा इत्युक्ते वार्धक्यं, वृद्धदशा यथा न प्राप्नुमः तत् विजराः। विना क्षयम् इत्युक्ते सर्वदा यौवनस्थितिः इति अर्थः। सर्वदा एव कदापि जरादशं न प्राप्नुमः यथा इति ते चिन्तयन्ति। कथं मृत्युः न भवति, विजराः कथं वयं भवेम, कथं निरामयाः अपि। निरामय इत्युक्ते किमपि व्याधिः इत्यादिकं न भवति, सर्वदा आरोग्यकरं, किमपि क्लेशकरं किमपि न भवति। एतत् चिन्तनं सम्यक् अस्ति किल। सर्वे अपि मानवाः अपि चिन्तयन्ति, परन्तु ते एतावत् सम्यक् न वदन्ति। अत्र श्लोके यथा अस्ति तथा सम्यक् न वदन्ति। श्लोके बहु सम्यक् उक्तम् अत्र। अमराः विजराश्चैव कथं स्यामः निरामयाः इति बुद्धिरासीत् तेषां। स्पष्टं किल। अग्रे तेषां चिन्तयतां तत्र बुद्धिः आसीत् विपश्चितां क्षीरोदमथनं कृत्वा रसं प्राप्स्याम तत्र वै। इदानीं क्षीरमथनेन अमृतं प्राप्य तेन रसेन वयं पिबामः, तदा एतत् सर्वं प्राप्यते इति ते जानन्ति। अमराः कथं विजराश्चैव कथं स्यामः इति, इत्युक्ते सामान्यकार्यं नास्ति किल, बहु कष्टकार्यमस्ति तथा। इदानीं कथं क्षीरोदमथनम् इत्युक्ते ततः निश्चित्य मन्थनं तत्र मथनं किं मन्थनं कथम् इति चिन्तयित्वा योक्त्रं कृत्वा वासुकिं इत्युक्ते महासर्पः, तस्य अतीव बृहत् परिमाणमस्ति इति कारणात् रज्जुः, योक्त्रम् इत्युक्ते रज्जुः इव। मथनार्थम् आवश्यकं किल। इदानीं पूर्वकाले तत्र क्षीरं दुग्धमपि मथनं कृत्वा घृतं नवनीतम् इत्यादिकम् उद्भवति किल। तथैव अत्र तदानीं तु रज्जुः भवति। अत्र वासुकिं, स्वयं वासुकिमेव योक्त्रं कृत्वा, भयङ्करमस्ति वासुकी इत्युक्ते भयङ्कररूपं। मन्थनं कृत्वा, मन्थनं कृत्वा इत्युक्ते अस्माकमपि पूर्वजाः किं कृतवन्तः, क्षीरदुग्धमन्थनेन घृतं नवनीतं, तस्य समये किं भवति, मन्थानम् इति एकं करणं भवति। करणम् इत्युक्ते यथा अस्माकं पाकशाला गृहे भवति, जानन्ति वा न जानन्ति वा अहं न जानामि। एकं करणं भवति, चमसः इत्यादिकं, दर्वी इत्यादिकस्थाने मन्थानम् एकं भवति, तेन मथनं कुर्वन्ति। मन्थानम् इत्युक्ते एकं करणम्, इन्स्ट्रुमेण्ट्, तेन मथनं कुर्वन्ति। परन्तु स्टिक् भवति, परन्तु एड्ज् मध्ये
शेप् भवति किञ्चित् तत् शेप् एड्ज् मध्ये यत् भवति इदानीं ते किं कृतवन्तः पर्वतमेव स्थापितवन्तः तत्र एड्ज् मध्ये पर्वतं स्थापितवन्तः इत्युक्ते कोन् शेप् पर्वतं कथं भवति that instrument that does that whisking so पर्वतं कृत्वा मन्दरं पर्वतं very strong इति कृत्वा ते किं कृतवन्तः ममन्तुः मन्थनं तथा कुर्वन्ति तत् इन्स्ट्रुमेण्ट् पर्वतमेव तथा कृत्वा मन्मथुः अमितौजसः अति बलवन्तः ते सर्वे अपि मन्थनं कृतवन्तः अथ एवं दीर्घकालेन वर्षसहस्रेण योक्त्र सर्प शिरांसि योक्त्र सर्पस्य बहूनि शिरांसि भवन्ति किल इत्युक्ते वासुकी इत्युक्ते भयङ्करसर्पः तस्य योक्त्र सर्पशिरांसि वमन्तः किं वमन्तः वमनं करोति सर्पस्य शिरं किं वमति इत्युक्ते अतिविषं सर्पः किं वमति विषमेव वमति किल परन्तु सामान्यविषं नास्ति अतिविषं वमति तत्र ददंशुः दशनैः शिलाः तस्य दशनानि भवन्ति सर्पस्य दशनं भवति किल तेन दंशं करोति चेत् मृगाः अपि मरणं प्राप्नुवन्ति किल सर्पः किं करोति शिलाः भवन्ति तत्र शिलानां दंशनं करोति कथं तस्य दंशनैः भयङ्करदंशनैः शिलादंशनमपि करोति सः सर्पः महाभयङ्करसर्पः तेन किम् अभवत् उत्पपात अग्निसङ्काशम् अग्निसदृशम् अग्निसमानम् उद्भवति किम् उद्भवति हालाहलमहाविषम् उद्भवति तेन दग्धं जगत् सर्वं जगतः नाशः आरभते तदानीं तेन दग्धं जगत् सर्वं सदेवासुरमानुषं देव असुर मानुष नाशनाय जगत् सर्वं दग्धं यथा भवति तदा आरभते अथ देवाः किं कृतवन्तः महादेवं शङ्करं शरणार्थिनः शरणं गच्छन्ति जग्मुः नाम गच्छन्ति शङ्करं पशुपतिं रुद्रं किं वदन्ति त्राहि त्राहि रक्षतु रक्षतु इति वदन्ति त्राणम् इत्युक्ते रक्षणं त्राहि त्राहि इति स्तुतिं कुर्वन्ति इति स्तुष्टुवुः इत्युक्ते स्तुतिं कुर्वन्ति एवमुक्तः ततो देवैः देवदेवेश्वरः प्रभुः प्रादुरासीत् तत्र आविर्भवति प्रत्यक्षम् आगच्छति ततो अत्रैव शङ्खचक्रधरः हरिः अपि आगच्छति हरः अपि आगच्छति तत्र कष्टं जनानां सर्वेषां भूतानां कष्टमस्ति कथं वयं सहायं कुर्मः इति आगच्छति उवाच एनं स्मितं कृत्वा रुद्रं शूलधरं हरिः किं वदति रुद्रं उवाच किं वदति स्मितं दैवतैः मध्यमाने तु यत् पूर्वं समुपस्थितं दैवतैः मध्यमाने यत् पूर्वं समुपस्थितं तत् यत् पूर्वं समुपस्थितम् इत्युक्ते इदानीं मन्थनसमये किं किम् आविर्भवति तस्मिन् काले समुद्रात् इत्युक्ते समुद्रात् किं किम् आविर्भवति पूर्वं किम् आविर्भवति इति अर्थः अस्ति पूर्वं प्रथमवारं विषः आविर्भवति किल
महाविषः। तत् प्रथमं यत् पूर्वं यत् आविर्भवति उद्भवति तत् त्वदीयम् इति वदति। इत्युक्ते तत् भवतः शङ्करस्य इति अर्थः। तत् तव इति वदति। किमर्थं? सुरश्रेष्ठ, हे सुरश्रेष्ठ शङ्कर, देवानां श्रेष्ठ, सुराणाम् अग्रतः हि यत् भवान् सुराणां पूर्वजः किल, भवान् प्रथम अग्रे सुराणां सर्वेषामपि अग्रतः इति कारणात् यत् पूर्वम् आगच्छति तत् भवतः एव समर्पणम् इति वदति। अग्रपूजाम् इह स्थित्वा, अग्रपूजा भवति किल सर्वदा, भवान् अत्र अग्रपूजाम् इदानीं स्वीकरोतु स्थित्वा, गृहाण इदं विषं प्रभो इति वदति, इति प्रार्थयति सः अपि। गृहाण इदं विषं प्रभो इति प्रार्थयति। इत्युक्त्वा, इत्युक्ते तत्र अन्यः कश्चित् कर्तुं तत् कार्यमपि कष्टं करणीयमपि, नो चेत् लोकनाशः भवति इति तत्र आपत् कालः अस्ति इदानीं, डेञ्जर् भवति लोकस्य, कथं तस्य तारणम् इति कृत्वा शङ्करं ते प्रार्थयन्ति इति अर्थः अस्ति। इत्युक्त्वा च सुरश्रेष्ठः तत्र एव अन्तरधीयत, देवतानां भयं दृष्ट्वा, इदानीं देवतानां भयं दृष्ट्वा श्रुत्वा वाक्यं तु शाङ्गिनः वाक्यम्, इत्युक्ते विष्णोः अपि वाक्यं श्रुत्वा हालाहलं विषं घोरं सङ्गृह्णाति, सञ्जग्राह। कथं सङ्गृह्णाति घोरं विषम्? इत्युक्ते यथा अमृतसमानं, यथा अमृतसमानं पिबति तथा शिवः हालाहलं विषं घोरं तथा पिबति। देवान् विसृज्य, तदानीं तत् कार्यं कृत्वा देवेशः गच्छति, विसृज्य सर्वान् देवान् विसृज्य भगवान् हरः गच्छति। ततः देवासुराः सर्वे ममन्तुः रघुनन्दन, पुनः ते पुनरावर्तनं कुर्वन्ति, मन्थनं, क्षीरमन्थनं, क्षीरोदमन्थनं, मथनं कुर्वन्ति। प्रविवेश अथ पातालं मन्थानः पर्वतोत्तमः। इदानीं अत्र मन्दरपर्वतः वर्तते किल, मन्दरपर्वतः एवं मथनं कृत्वा कृत्वा पातालमेव प्रविशति, अधः प्रविशति। मन्थानः पर्वतोत्तमः मन्दरः पातालं प्रविशति। ततः देवाः स गन्धर्वाः स्तुतिं कुर्वन्ति, तुष्टुः इत्युक्ते स्तुतिं कुर्वन्ति। मधुसूदनं स्तुतिं कुर्वन्ति। त्वं गतिः सर्वभूतानामपि त्वं गतिः, विशेषेण द्विवौकसां विशिष्य देवानां भवानेव गतिः, सर्वभूतानामपि भवानेव गतिः इति वदति। पालय अस्मान् इत्युक्ते अस्मान् पालयतु महाबाहो, गिरिम् उद्धर्तुमर्हसि। इदानीं गिरिः मन्दरः अधः गच्छति, कथं तस्य उद्धरणं? यदि उपरि उद्धरणमस्ति तर्हि कार्यं सम्यक् भवति किल। इदानीं तत्र भारमस्ति इति कारणात्, कार्यभारमपि अस्ति कारणात् अधः गच्छति। इदानीं तस्य उद्धरणं कथम् इति ते कष्टम् अनुभूय प्रार्थनां कुर्वन्ति विष्णोः। इति श्रुत्वा ऋषिकेशः कामठं रूपम् आस्थितः। कामठम् इत्युक्ते कूर्मः भवन्तः जानन्ति? तदेव कूर्मो, यथा कूर्मोऽङ्गानि सर्वशः इति भगवद्गीता मध्ये। कामठं कूर्मरूपम् आस्थितः पर्वतं पृष्ठतः कृत्वा, इत्युक्ते सम्पूर्णं पर्वतं सः किं करोति? उद्धरति, उद्धृत्य तस्य स्वस्य पृष्ठभागे स्थापयति।
कृत्वा किं करोति इदानीम् उद्धरति पर्वतस्य उपरि कृत्वा शयनं करोति तत्र इत्युक्ते क्षीर समुद्रे इति अर्थः तेन तेषां मथनकार्यं भवतु इति शिष्ये इत्युक्ते तत्र शेते इति अर्थः शयनं करोति तत्र उदधौ इत्युक्ते समुद्रे इति अर्थः उदधिः इत्युक्ते समुद्रः उदधिः उदधौ समुद्रे हरिः सः विष्णुः एवं शङ्करः विष्णुः अपि उभौ अपि साहाय्यं कुरुतः पर्वताग्रं तु लोकात्मा हस्तेन आक्रम्य केशवः हस्तेन आक्रम्य पर्वताग्रं तु लोकात्मा सः केशवः देवानां मध्यतः स्थित्वा ममन्त पुरुषोत्तमः सः अपि मथनं सहायं करोति अतः दीर्घकालं वर्षसहस्रेण आयुः वेदमयः पुमान् उदतिष्ठत् सुधर्मात्मा सदण्डः सकमण्डलुः अथ धन्वन्तरिः नाम ततः उद्भवति वेदमयः पुमान् आयुः कः सः दण्डेन सह कमण्डलुना सह कः उद्भवति इत्युक्ते तस्य नाम धन्वन्तरिः इति अस्ति धन्वन्तरिः नाम उद्भवति ततः सागरात् पुनः अप्सराश्च धन्वन्तरिः सुवर्चसः धन्वन्तरिः अप्सराश्च अपि सुवर्चसाः अतीव दीप्यं उत्तमवर्णम् इति अर्थः अस्ति अप्सराः अपि ततः उद्भवाः एताः सर्वाः अप्सराः अपि किमर्थम् अप्सरः इति नाम आगच्छति इत्युक्ते अप्सु इत्युक्ते जलेषु सागरजलेषु अप्सु निर्मथनात् रसात् तस्मात् तस्मात् वरस्त्रियः इत्युक्ते श्रेष्ठस्त्रियः ताः सर्वाः उद्भवन्ति किल अतः एव अप्सु निर्मथनात् एव रसात् उद्भवाः इति कारणात् उत्पेतुः मनुजश्रेष्ठ तस्मात् अप्सरसः अभवन् किमर्थम् अप्सरसः इति नाम इति अत्र एकेन वाक्येन उक्तम् अप्सु निर्मथनात् एव रसात् तस्मात् वरस्त्रियः उत्पेतुः इत्युक्ते उत्पतन्ति बहिर् उद्भवन्ति इति अर्थः मनुजश्रेष्ठ हे राम तस्मात् अप्सरसः अभवन् किमर्थम् अप्सरसः अभवन् इति प्रश्नः तत्र वाक्यम् उत्तरम् बह्व्यः ते इत्युक्ते 60 कोट्यः अभवन् तासाम् अप्सराणां सुवर्चसाम् असङ्ख्येयाः तु काकुत्स्थः याः तासां परिचारिकाः अपि उद्भवन्ति सेवां कर्तुम् अप्सरसां सुवर्चसां सुन्दररूप वर्णः सुन्दरः अस्ति इति सुवर्चसां परिचारिकाः कति सन्ति अत्र 60 कोट्यः अप्सरसः भवन्ति किल परन्तु परिचारिकाः कति सन्ति कति उद्भवन्ति इत्युक्ते तत्र संख्यातुं न शक्यते इति असङ्ख्येयाः इति वदन्ति हे काकुत्स्थ हे राम याः तासां परिचारिकाः न ताः स्म प्रतिगृह्णन्ति इदानीं ताः सर्वाः उद्भवन्ति किल तत्र कश्चित् प्रतिगृह्णन्ति वा इत्युक्ते विवाहं प्रणयम् इत्यादिकं तदर्थं कश्चित् प्रतिगृह्णाति वा ताः इत्युक्ते न तत्र कोऽपि नासीत् तां
इच्छन्ति इति कः भवति इति तत्र देवदानवाः वा इत्युक्ते न आसीत्। अतः अप्रतिग्रहणात् एव ताः साधारणाः इति स्मृताः। तेषाम् अपरः नाम अपि अस्ति, साधारणाः इति नाम अपि अस्ति अपरं। किमर्थम् इत्युक्ते अत्र न ताः प्रतिगृह्णन्ति सर्वे इति कारणात्। ततः तदनन्तरं किम् अभवत्? वरुणस्य कन्या वारुणी, वरुणस्य पुत्री अपि उद्भवति। हे रघुनन्दन उत्पपात इत्युक्ते उत्पतति समुद्रात्। ये महाभागाः मार्गमाणाः परिग्रहं, सा अपि मार्गमाणा भवति, पश्यति इतस्ततः कः मां परिगृह्णाति इति पश्यति। दितेः पुत्राः न तां राम जगृहुः इत्युक्ते दितेः पुत्राः तां वारुणीं न गृह्णाति। वारुणी का वरुणात्मजा, वरुणात्मजां न गृह्णाति। अतः आदितेः सुताः तु, हे वीर हे राम, आदितेः सुताः तु जगृहुः, ते स्वीकुर्वन्ति वारुणीं। जगृहुः ताम्, ताम् इत्युक्ते कां, जगृहुः ताम्, ताम् इत्युक्ते वारुणीं, वरुणात्मजां। सा का इत्युक्ते अनिन्दिताम् इत्युक्ते निन्दारहिताम् इत्युक्ते शुद्धात्मा सा इति अर्थः। असुराः तेन दैतेयाः, सुराः तेन अदितेः सुताः इत्युक्ते किमर्थं दैतेय दितिपुत्राः के इति अत्र भवन्ति। यस्मात् कारणात् अदितेः पुत्राः वारुणीं स्वीकृतवन्तः, तस्मात् कारणात् अदितेः पुत्राः सुराः इति अत्र कथनं मुख्यमस्ति। तत् कथं दैतेयाः इत्युक्ते के? असुराः, तेन कारणेन। देवाः के इत्युक्ते अदितेः पुत्राः, सुराः तेन अदितेः। सुराः असुराः कथं नाम इति अत्र अस्ति। हृष्टाः प्रमुदिताः च आसन् वारुणी ग्रहणात् सुराः। सुराः किमर्थं हृष्टाः अभवन्, प्रमुदिताः सन्तुष्टाः अभवन् इत्युक्ते तत्र वारुणी ग्रहणमेव कारणमस्ति इति वदन्ति। तदनन्तरं किम् उद्भवति क्षीरात्? उच्चैश्रवाः, अश्वः भवन्तः जानन्ति किल, अश्वस्य नाम उच्चैश्रवाः। हयः श्रेष्ठः इत्युक्ते अश्वः श्रेष्ठः, हयश्रेष्ठः। तदनन्तरं किम् अभवत्? कौस्तुभं मणिरत्नम् अपि उद्भवति किल समुद्रात्। उदतिष्ठन् नरश्रेष्ठः, तथैव अमृतम् उत्तमम्, तथैव अमृतम् उत्तमम् अपि उद्भवति। भवन्तः एतत् जानन्ति किल, उदतिष्ठन् नरश्रेष्ठ, एवम् उत्तिष्ठन्। अथ तस्य कृते राम महान् आसीत् कुलक्षयः। इदानीम् अमृतस्य प्राप्त्यर्थं युद्धं भवति किल, तत्र कुलक्षयः अपि भवति। अदितेः तु ततः पुत्राः, अदितेः पुत्राः इत्युक्ते सुराः, दितिपुत्रान् अयोधयन्, दितिपुत्रान् अयोधयन् इत्युक्ते योधयन्ति इति अर्थः। योधयन्ति इत्युक्ते युद्धं कुर्वन्ति। एकताम् अगमन् सर्वे, एकतः सर्वे गच्छन्ति असुराः, राक्षसैः सह एकतः गच्छन्ति युद्धार्थम्। अपरतः युद्धं देवाः सुराः भवन्ति अपरतः। एवं युद्धम् आसीत् महाघोरं।
वीर हे राम त्रैलोक्य मोहनम त्रिलोकमपि मोहः यथा भवति तादृश घोर युद्धम् अभवत्। यदा क्षयं गतं सर्वं तदा विष्णुः महाबलः अमृतं सः आहरत् तूर्णं शीघ्रं सः अमृतं गृह्णाति हस्ते मायाम् आस्थाय मोहिनीं मोहिनी रूपं माया रूपम् आस्थाय प्राप्य ये गताभिमुखं विष्णुम् अक्षरं ये विष्णुं प्रति अभिमुखं ये गच्छन्ति ये गताभिमुखं विष्णुम् अक्षरं सः विष्णु उत्तमोत्तम अक्षरः सः। अतः पुरुषोत्तमं ये अभिमुखम् इत्युक्ते युद्धार्थं ये विष्णुं प्रति गच्छन्ति यत्र अमृतं भवति सः विष्णु किं करोति तेन विष्णुना संपिष्टाः ते सर्वे। सो विष्णुना ते संपिष्टाः इत्युक्ते चूर्णं चूर्णं करोति सर्वान् इत्युक्ते नाशयति इति अर्थः। यत्र विष्णुं प्रति युद्धं कर्तुं गच्छति चेत् नाशमेव प्राप्नुवन्ति ते युद्धे इति संपिष्टाः। ते पिष्टं पिष्टम् इत्युक्ते भवन्तः गोधूमचूर्णं किञ्चित् जलं तत्र स्थाप्य पिष्टं कुर्वन्ति किल, पेषणं कुर्वन्ति किल, एवं मर्दनं मर्दनं तथा सर्वान् अपि मर्दयति नाशयति इति अर्थः अस्ति। पिष्टाः ते सर्वे। तदा युद्धे विष्णुना प्रभविष्णुना अदितेः पुत्राः इत्युक्ते अदितेरात्मजाः वीराः पुनः दितेः पुत्रान् जग्निरे। दितेः पुत्रान् घ्नन्ति इत्युक्ते हिंसन्ति मारयन्ति यथा ते नाशनं प्राप्नुवन्ति तथा घ्नन्ति। के अदितेः पुत्राः दितेः पुत्रान् जग्निरे अस्मिन् घोरे महायुद्धे दैत्येयादित्ययोः भृशम् अत्यन्तं दैतेय आदित्ययोः दैतेयः आदित्ययोः इत्युक्ते दितेः पुत्राः अदितेः पुत्राः आदित्याः दैतेयाः उभयोः महायुद्धे भृशम् अत्यन्तम् अस्मिन् घोरे एवं हननं भवति। दितेः पुत्राणां मरणं भवति। निहृत्य निहत्य इत्युक्ते हननं कृत्वा दितिपुत्रान् इत्युक्ते असुरान् राज्यं प्राप्य पुरन्दरः। इन्द्रः राज्यं प्राप्नोति शासनं करोति सन्तुष्टः इन्द्रः मुदितः नाम सन्तुष्टः। लोकान् स ऋषि संघान् सचारणान् चारण ऋषि समूहेन सह लोकान् शासनं करोति मुदितः पुरन्दरः इति कथा अत्र। अग्रे पंचचत्वारिंशः सर्गः। हतेषु तेषु पुत्रेषु दितिः। इदानीं दितेः पुत्राः हताः किल। यदा सति सप्तमी यदा ते हताः पुत्राः इत्युक्ते हतेषु तेषु पुत्रेषु दितिः परम दुःखिता मारीचं कश्यपं। कश्यप महर्षिः भवति तस्य नाम मारीचः अपि अस्ति सः एव। कश्यपं मारीचं नाम भर्तारम् इदम् अब्रवीत्। किम् अब्रवीत्? हतपुत्रास्मि भगवन्। हतपुत्रा अहमस्मि हे भगवन् मम पुत्राः हताः इति अस्ति अर्थः। पुत्रैः महात्मभिः शक्रहन्तारम् इच्छामि पुत्रं दीर्घतपोर्जितम्। इदानीं दीर्घतपकारणेन शक्रहन्तारम् इच्छामि। यः मम पुत्रः भविष्यति यथा भवतु यथा इन्द्रस्य हननं करोति तथा मम वरं ददातु इति याचते सा दितिः।
साहं सा इत्युक्ते हतपुत्र दुःखिता अहं तपश्चरिष्यामि तपः चरिष्यामि तपः चरामि गर्भं मे दातुमर्हसि इत्युक्ते पुत्र प्राप्त्यर्थं वरं गर्भं यथा तथा भवति तथा ददातु इति वरं याचते। ईश्वरं शक्रहन्तारम् इत्युक्ते महा ईश्वरप्रभावः यथा शक्रस्यापि अतिबलवान् तथा वरं ददातु इति स्वम् अनुज्ञातुमर्हसि स्वं माम् अनुजानातु तथा तथा अनुज्ञां ददातु इति वदति। तस्याः तद् वचनं श्रुत्वा मारीचः कश्यपः तदा प्रत्युवाच महातेजा दितिं परमदुःखितां। दितिं किं वदति? एवं भवतु भद्रं ते एवं भवतु भद्रं ते शुचिः भव इति वदति। यदि भवती शुचिः भवति हे तपोधने जनयिष्यसि पुत्रं त्वं शक्रहन्तारम् आहवे। युद्धे यदा शक्रस्यापि अति बलवान् भवति तदा जनयिष्यति। यदि शुचिर्भवति चेत् तर्हि करोति इति वदति। पूर्णे वर्षसहस्रे तु शुचिर् यदि भविष्यति। अत्र यदि इति पदमस्ति। दीर्घकालं वर्षसहस्रं तपं कृत्वा तदनन्तरं तावत् पर्यन्तं शुचिः यदि भविष्यसि पुत्रं त्रैलोक्यहन्तारं मत्तः त्वं जनयिष्यसि। मत् कारणात् मत् प्रभावात् मत् वरात् जनयिष्यसि इति वदति, वरं ददाति। एवम् उक्त्वा महातेजाः पाणिना सम्ममार्जताम् इत्युक्ते आश्वासयति इति अर्थः। पाणिना सम्ममार्ज इत्युक्ते दुःखितां दुःखं यदा दूरं भवति तथा। ताम् आलभ्य ततः स्वस्ति इत्युक्त्वा तपसे ययौ। गते तस्मिन् नरश्रेष्ठ दितिः परमहर्षिता। कुशप्लवं समासाद्य तपः तेपे सुदारुणम्। गते तस्मिन् इत्युक्ते यदा कश्यपः गतवान् तदा सतिसप्तमी। हे नरश्रेष्ठ हे राम, दितिः परमहर्षिता हर्षिता हर्षेण इदानीं किं करोति? कुशप्लवम् इति स्थानं क्षेत्रम् एतत् क्षेत्रं तत्र गत्वा समासाद्य प्राप्य तस्मिन् स्थले इत्युक्ते कुशप्लवस्थले तपः तप्यति। सा दितिः सुदारुणम् इत्युक्ते अति दीर्घकालम् अति कष्टं यत् भवति तादृशतपः तस्यां हि कुर्वत्याम् इदानीं सा कुर्वती अस्ति। इदानीं पुनः सति सप्तमी। तपस्तस्यां हि कुर्वत्यां परिचर्यां चकार सहस्राक्षः नरश्रेष्ठ परया गुणसम्पदा। सः इन्द्रः सहस्राक्ष इत्युक्ते इन्द्रः तस्याः परिचर्यां करोति इत्युक्ते सेवां करोति। गुणसम्पदा परया गुणसम्पदा इत्युक्ते उत्तमोत्तमगुणयुक्ता युक्तेन गुणयुक्तेन सः इन्द्रः तस्याः परिचर्यां करोति। इत्युक्ते तपः काले शरीरस्यापि कष्टं भवति किल, अतः सः साहाय्यं करोति। अग्निं कुशान् काष्ठम् अपः फलं मूलं तथैव च एतत् सर्वं निवेदयति। न्यवेदयत् सहस्राक्षः यच्च अन्यदपि काङ्क्षितं। यत् यत् काङ्क्षितं दितिना तत्तत् सर्वं सः निवेदयति। अग्निं वा कुशान् वा काष्ठं वा आपः जलं वा फलं वा मूलं वा यत् किमपि सर्वं तत्र सहायं करोति। निवेदयत् सहस्राक्षः यच्च अन्यदपि काङ्क्षितं। गात्रसंवाहनैश्चैव। गात्रसंवहनम् इत्युक्ते मसाज्। गात्रसंवाहनं कदाचित् शरीरस्य अलसः श्रान्तः इत्यादिकं भवति। तपकारणात् कष्टं भवति। श्रम अपनयं श्रमः भवति।
श्रम दूरं करोमि कथं भवति श्रम अपनयनैः श्रम अपनयनं कथं भवति इत्युक्ते गात्र संवाहनं किल गात्र संवाहनैश्चैव श्रम अपनयनैः तथा शक्रः सर्वेषु कालेषु दितिं सेवते परिचचार इत्युक्ते परिचर्यकार्यं सेवते इति अस्ति पूर्णे वर्षसहस्रे सा दशोने रघुनन्दन इदानीं वर्षसहस्रं सम्पूर्णमभवत् वा इत्युक्ते दश ऊन भवति 10 वर्ष ऊन वर्षसहस्रम् इदानीं भवति 10 ऊन वर्षसहस्रं पूर्णं भवति पुनः सति सप्तमी 10 ऊन वर्षसहस्र पूर्णः इत्यत्र 10 ऊने वर्षसहस्रे पूर्णे हे रघुनन्दन दितिः परमसंहृष्टा सहस्राक्षम् अथ अब्रवीत् इन्द्रं किम् अब्रवीत् तपश्चरन्त्या वर्षाणि 10 वीर्यवतां वर इदानीं 10 वर्षाणि तपश्चरन्त्याः अवशिष्टानि मम कति अवशिष्टानि वर्षाणि 10 वर्षाणि अवशिष्टानि भद्रं ते भ्रातरं द्रक्ष्यसे ततः द्रक्ष्यसे भ्रातरं तदनन्तरं भवान् द्रक्ष्यसि भ्रातरं कीदृशं यम् अहं त्वत्कृते पुत्र तम् आधास्ये जयोत्सुकम् इत्युक्ते जयं प्राप्नोति त्रैलोक्यविजयमपि सः प्राप्नोति पुत्र भोक्ष्यसि त्रैलोक्यमपि भोक्ष्यसि सः विज्वरः सः बलवान् भविष्यति याचितेन सुरश्रेष्ठा पित्रा तव महात्मना महात्मना इत्युक्ते कश्यपेन सुरश्रेष्ठा हे इन्द्र याचितेन सः याचितेन कश्यपेन महात्मना वरः दत्तः इति वदति कथं वरः दत्तः वर्षसहस्रान्ते सुतं प्रति वरः दत्तः इत्युक्त्वा च दितिः तत्र प्राप्ते मध्यं दिनेश्वरे एवं वदति तेन किं भवति इन्द्रस्यापि इदानीं भीतिः भवति किल भयं भवति तस्य नाशः भवति इति भयं भवति सः किं करोति इन्द्रः अग्रे पश्यन्तु इत्युक्त्वा च दितिः तत्र प्राप्ते मध्यं दिनेश्वरे इत्युक्ते दिनेश्वरः इत्युक्ते सूर्यः यदा मध्यं दिनं प्राप्नोति इत्युक्ते अत्यन्तं तपति किल सूर्यः तदा किम् अभवत् निद्रा आगच्छत् तस्याः श्रान्ता इत्यादि निद्रया अपहृता सा देवी दिदिः तदानीं पादौ कृत्वा अतः शीर्षतः तस्याः पादौ कुत्र भवति शीर्षस्य समीपे निद्रासमये आगच्छतः पादौ कुत्र कृत्वा अथ इत्युक्ते शीर्ष इत्युक्ते शिरसमीपे पादौ तत्र भवतः दृष्ट्वा ताम् अशुचिं तदानीम् अशुचिः भवति सा पूर्वं तपः शुचिः आवश्यकी इति वदति किल कश्यपः अपि एवं यदा अशुचिः भवति शक्रः पादयोः कृतमूर्धजां मूर्ध इत्युक्ते शिरः मूर्धज इत्युक्ते केशः पादयोः केश प्रापणे शिरः स्थाने कृतौ पादौ जहास च मुमोद च हसति तदानीं शक्रः किमर्थम् इत्युक्ते इदानीं तपभङ्गम् अशुद्धम् अस्ति इति मोदते इन्द्रः अपि तस्याः शरीरविवरम् इत्युक्ते शरीरस्य रन्ध्रं यत्र भवति तत्र प्रविशति पुरन्दरः इन्द्रः गर्भं च सप्तधा राम चिच्छेद परमात्मवान् सप्तधा छेदनं करोति
तस्य वज्रायुधेन गर्भं विद्यमानः ततः यदा भेदनं करोति गर्भस्य इन्द्रः विद्यमानः ततः गर्भः वज्रेण शतपर्वणा इत्युक्ते वज्रायुधे शतशः तत्र स्पोक्स् भवति किल इत्युक्ते खड्ग इव तेन सह भेदनं करोति तदानीं रुरोद रोदनस्वरं सुस्वरं रोदनस्वरं गर्भस्य शृणोति रुरोद सुस्वरं राम ततः दितिः अबुध्यत दितेः निद्राभङ्गं यथा भवति तदा गर्भस्य रोदनं शृणोति इन्द्रः तदा किं वदति इन्द्रः मा रुदः इति वदति मा रुदः चेति गर्भं शक्रः अभ्यभाषत गर्भम् अभ्यभाषते शक्रः अभिभाषते बिभेद च महातेज रुदन्तम् अपि वासवः इत्युक्ते बहु घोरमस्ति एतत् श्रवणमपि रुदन्तमपि इन्द्रः महातेज विद्यते बिभेद इत्युक्ते खण्डशः कर्तयति न हन्तव्यम् इति एव दितिः अब्रवीत् दितिः किं वदति तथा न हन्तव्यम् इति वदति तदानीं तस्य गौरवात् निष्पपात ततः शक्रः मातुर्वचनगौरवात् तस्याः वचनगौरवात् बहिरागच्छति प्राञ्जलिः वज्रसहितः दितिं शक्रः अभ्यभाषत प्राञ्जलिः कृत्वा वज्रेण सह वज्रसहितः दितिं शक्रः अभिभाषते अशुचिः देवी अशुचिः हे देवी अशुचिः सुप्तासि पादयोः कृतमूर्धजा एवम् अस्ति चेत् तथा भवति इति अत्र अस्ति नियमः अस्ति तथा सुप्तासि पादयोः कृतमूर्धजा तद् अन्तरम् अहं लब्ध्वा तस्मात् कारणात् इति शक्रहन्तारम् आहवे सः शक्रहन्ता इति युद्धे भवति इति कारणात् अपिन्दं सप्तधा देवी तन्मे त्वं क्षन्तुमर्हसि यत् मया तथा कृतं तत् तथा क्षन्तुमर्हसि इति वदति सा अबिदं मया तन्मे अबिन्धम् इत्युक्ते भेदनं कृतवान् इति अर्थः अस्ति तन्मे अबिन्दं सप्तधा तत् गर्भं तत् त्वं क्षन्तुमर्हसि इति क्षमां याचते सः इन्द्रः अग्रिम 47 सर्गः सप्तधातु कृते गर्भे दितिः परमदुःखिता सहस्राक्षं दुराधर्षं वाक्यं सानुनय अब्रवीत् मम अपराधात् गर्भोऽयं सप्तधा शकलीकृतः इत्युक्ते खण्डशः कृतः इति शकलीकृतः एतत् मम अपराधमेव इति सा वदति सप्तधा कृते गर्भे दितिः परमदुःखिता सहस्राक्षं दुराधर्षं सहस्राक्षः वीर्यवान् दुरादर्श अनटैकेबल दुरादर्शम् इति किं वाक्यम् वदति इत्युक्ते सानुनयवाक्यं वदति अनुनयम् इत्युक्ते यथा तत्र इत्युक्ते मम एव अपराधः इति तादृशवाक्यं वदति न अपराधः हि देवेश तव अपराधः नास्ति इति वदति तव तथा कार्यं करणीयमेव अशुचि यत्र भवति तथा करणीयमेव मम एव अपराधः भवतः अपराधः नास्ति इति एव सानुनयवाक्यं तत् तव अत्र बलसूदन प्रियं त्वत् कर्तुमिच्छामि इदानीं सा चिन्तयति अहं पूर्वं किमर्थम् अप्रियं कर्तुम् इष्टवती इदानीं प्रियं त्वत्
तव कर्तुमिच्छामि इति चिन्तयति सा। मम गर्भविपर्यये, इदानीं गर्भस्य विपर्ययः भवति किल, पूर्वं तथा शक्रहन्ता भवति इति अप्रियं चिन्तयति, इदानीं तथा न भवतु। अविपर्यय गर्भविपर्यये कारणात् किं करोति सा, मरुतां सप्त सप्तानां स्थानपाला भवन्तु ते इति वरं इति प्रार्थयति इन्द्रं। यथा सप्त मरुताः स्थानपालकाः तवैव रक्षणं करोतु इति पृच्छति। पूर्वं तव मरण कारणं भवतु इति पूर्वम् अप्रियं पूर्वमासीत् तस्याः चिन्तनम्, इदानीं प्रियं चिन्तयति। इत्युक्ते तथा करोतु, सप्तधा विभागः कृतः किल खण्डशः, इदानीं सप्त मरुतानां स्थानपालाः ते भवन्तु इति याचते। वातस्कन्धा इमे सप्त चरन्तु दिवि पुत्रका, दिवि वातस्कन्धाः इति कृत्वा इमे सप्त, एते सप्त चरन्तु दिवि देवलोके तथा मारुताः इति विख्याता दिव्यरूपाः मम आत्मजाः। अत्र मारुताः इति कथम् आगच्छति पदम् इत्युक्ते मारुदः इति कृत्वा शक्रः भेदनं करोति इति घोरमस्ति एतत्। कथम् एतत् आगच्छति पदम् इति, मारुता इति विख्याता दिव्यरूपा मम आत्मजा। ब्रह्मलोकं चरतु एकः, इंद्रलोकं तथा परः। एकः सप्तधा कृतं किल, इदानीम् एकः ब्रह्मलोकं चरतु, एकः इंद्रलोकं चरतु, तथा परः दिव्यवायुः इति अपरः ख्यातः, तृतीयोऽपि महायशाः, एवं चत्वारः तु सुरश्रेष्ठः दिशः। इदानीं प्रथमः ब्रह्मलोकं चरति किल, द्वितीयः इंद्रलोकं चरति, तृतीयः दिव्यवायुः भूत्वा सर्वत्र सञ्चरति, दिव्यवायुः भूत्वा तथैव वायुः उद्भवति इति कथा सारांशः अस्ति अत्र। ख्यातः तृतीयः अपि, तृतीयः प्रथमः ब्रह्मलोकं, द्वितीयः इंद्रलोकं, तृतीयः वायुः भूत्वा चरति, महायशाः, वायुः सर्वेपि जानन्ति। इदानीं कति अवशिष्टाः, चत्वारः अवशिष्टाः किल सप्तसु, ते सर्वे दिशः भवन्ति। इदानीं कथम् अस्माकं दिशः, अस्माकमपि लोके दिशः कथम् अभवत् इत्युक्ते एतदेव कारणं। पूर्वं दिशाः न आसन्, पूर्वं वायुः न आसीत् पूर्वम्। एवम् अत्र उत्पत्तिः, लोकोत्पत्तिकारणं कथम् अभवत् इति पुराणम् एतत् सर्वम्। तव शासनात् संचरिष्यन्ति भद्रं ते कालेन हि महात्मजाः, त्वत्कृतेन एष नाम्ना वै मारुता इति विश्रुताः। तस्याः तद्वचनं श्रुत्वा सहस्राक्षः पुरन्दरः इन्द्रः उवाच प्राञ्जलिः वाक्यम् इति इदं बलसूदनः, सर्वमेतत् यथा उक्तं ते भविष्यति न संशयः। तथैव करोमि अहं यथा भवती उक्तवती इति इन्द्रः वदति। सर्वमेतत् यथा उक्तं तव भविष्यति न संशयः, तथैव कर्तुमपि अहं साहाय्यं करोमि इति। विचरिष्यन्ति भद्रं ते देवरूपाः तव आत्मजाः मरणं न प्राप्नुवन्ति, विचरिष्यन्ति देवरूपाः भविष्यन्ति इति वदति। इत्युक्ते द्वितीयः पुत्राः असुराः किल, तथापि ते देवरूपाः भूत्वा विचरिष्यन्ति इति वदति। एवं तौ निश्चयं कृत्वा, निश्चयं तथा अंगीकारं कृत्वा जातौ पुत्रौ तपोवने, जातपुत्रौ तपोवने, जातापुत्रौ तपोवने, मातापुत्रौ,
माता पुत्रौ तपोवने, तत्र प्रिण्टिङ्ग् न दृष्टं सम्यक्। एवं कृत्वा उभौ तौ माता पुत्रौ तपोवने जग्मतुः त्रिदिवं राम, गच्छन्ति त्रिदिवं गच्छन्ति राम, कृतार्थौ इति न श्रुतं तथा पुराणम् अस्माकं श्रुतं। यथा पुराणं श्रुतं तथा वदति किल, अन्यत् किमपि न वदति किल। घोरं वा उत्तमं वा वयं न जानीमः एतत् सर्वम् इति। कृतार्थौ इति न श्रुतम् एष देशः स काकुत्स्थ महेन्द्रात् उषितः, महेन्द्रादि उषितः पुरा। एतत् सर्वं महेन्द्रः अत्रैव आसीत् पुरा इति अस्ति। दितिं यत्र तपः सिद्धाम् एवं परिचचार, यत्र परिचर्य कार्यं करोति एतत् सर्वं तत् विशालपुरी पुण्यभूमि, एतत् सर्वं तत्र एव अभवत् इति। इक्ष्वाकोस्तु नरव्याघ्रपुत्रः परमधार्मिकः अलम्बुषायाम् उत्पन्नः विशालः इति विश्रुतः। इक्ष्वाकोः वंशे अलम्बुषा इति सा अस्ति। अलम्बुषा इति अलम्बुषायाम् इत्युक्ते तस्यां महाराण्याम् उत्पन्नः विशालः इति विश्रुतः। विशालः इति महाप्रसिद्धः राजा आसीत् पूर्वं। तेन च आसीत् स्थाने विशाला इति पुरी कृता। तेन एव निर्मिता एतत् पुरी। अतः पुर्याः नाम अपि विशालापुरी इति नाम अभवत् इति विशालापुरी कथनं वदति। कथम् इन्द्रस्यापि महाराजस्यापि उभयमपि वदति। विशालस्य सुतः राम। इदानीं विशालस्य सुतः कः इक्ष्वाकु वंशेषु? तस्य नाम हेमचन्द्रः महाबलः। तस्य अनन्तरः कः इत्युक्ते हेमचन्द्रस्य पुत्रः कः इत्युक्ते सुचन्द्रः, विख्यातः प्रसिद्धः। सुचन्द्रतनयः कः? धूम्राश्वः इति विश्रुतः प्रसिद्धः हे राम इति वदति। सुचन्द्रतनयो राम धूम्राश्वः इति विश्रुतः। इदानीं धूम्राश्वस्य पुत्रः कः इत्युक्ते सृञ्जयः। तत् कथं वदन्ति? धूम्राश्वतनयश्चापि सृञ्जयः समपद्यत इत्युक्ते सम्पद्यते। सम्पद्यते इत्युक्ते उद्भवति स्म। समपद्यत भूतकालरूपम्। सृञ्जस्य सुतः कः इत्युक्ते सहदेवः। श्रीमान् सहदेवः तस्य नाम। प्रतापवान् वीरः। इदानीं सहदेवस्य पुत्रः कः? कुशाश्वः। कुशाश्वः सहदेवस्य पुत्रः परमधार्मिकः। कुशाश्वस्य पुत्रः कः? सोमदत्तः। कुशाश्वस्य महातेजा सोमदत्तः प्रतापवान्। काकुत्स्थः कः इत्युक्ते सोमदत्तस्य पुत्रः। अतः एव काकुत्स्थः इति वंशपरम्परमपि ते वदन्ति। रामं वा दशरथं वा, यथा रघुवंशे राघवः इति यथा वदन्ति तथैव काकुत्स्थः इति अपि वदन्ति। सोमदत्तस्य पुत्रस्तु काकुत्स्थः इति विश्रुतः इति प्रसिद्धः। तस्य पुत्रः महातेजा सम्प्रति एष पुरीम् इमां। काकुत्स्थस्य पुत्रः कः? सुमतिः। तस्य पुत्रः इत्युक्ते काकुत्स्थस्य पुत्रः महातेजाः सम्प्रति इत्युक्ते इदानीं पुरीम् इमां कः पालयति इत्युक्ते आवसति इत्युक्ते अत्र निवसति। आवसत् परमप्रख्यः इत्युक्ते परमप्रसिद्धः। तस्य नाम किं? सुमतिः। दुर्जयः इत्युक्ते दुराधर्षः, अनकंक्वरेबल, अनअटैकेबल। दुर्जयः इत्युक्ते अनकंक्वरेबल, दुराधर्षः इत्युक्ते अनअटैकेबल इत्युक्ते प्रतापवान् एव।
सुमतिः नाम दुर्जयः। इक्ष्वाकोः तु प्रसादेन सर्वे वैशालिका नृपाः। इक्ष्वाकोः प्रसादेन सर्वे अपि वैशालिकाः नृपाः दीर्घायुषः महात्मानः वीर्यवन्तः सुधार्मिकाः। इह अद्य रजनीम् एकां सुखं स्वप्स्यामहे वयम्। अस्मिन् पुरे विशालपुरी अस्ति किल, इदानीं सम्पूर्णं कथां वदति उक्त्वा अत्र अद्य इत्युक्ते रात्रिपर्यन्तं सायङ्कालपर्यन्तं कथां वदति विश्वामित्रः इति अर्थः अस्ति। बहु कथाः। रजनीमेषां सुखं स्वप्स्यामहे वयं श्वः प्रभाते। अद्य रात्रि अद्य रजनीम् एकाम् अत्रैव स्वप्स्यामहे वयं सुखं। श्वः प्रभाते नरश्रेष्ठ जनकं द्रष्टुम् अर्हसि। जनकमहाराज कुत्र अस्ति? मिथिलानगरं द्रष्टुम् अर्हसि इति वदति। सुमतिः तु महातेजा विश्वामित्रम् उपागमत्। विश्वामित्र आगतवान् इति कारणात् तस्य दर्शनार्थं सुमतिः राजा अपि विश्वामित्रम् उपागच्छति, समीपम् आगच्छति इति अर्थः। ते गौरव अर्थं। श्रुत्वा नरवरश्रेष्ठः इत्युक्ते नरवरश्रेष्ठः नराणां वरः तेषामपि श्रेष्ठः इत्युक्ते नरश्रेष्ठानामपि श्रेष्ठः ईशः सुमतिः प्रत्यागच्छत्। महायशाः पूजां च परमां कृत्वा सोपाध्यायः सबान्धवाः तथा प्राञ्जलिः कुशलं पृष्ट्वा विश्वामित्रमथाब्रवीत्। सुमतिः महाराजा किम् अब्रवीत्? प्राञ्जलिः कुशलं पृष्ट्वा, कुशलं पृच्छति विश्वामित्रं पृष्ट्वा पूजां कथं करोति? उपाध्यायैः सह बान्धवैः सह आगत्य पूजां करोति विश्वामित्रस्य। किं वदति? धन्योऽस्मि इति वदति, अनुगृहीतोऽस्मि इति वदति। यस्य मे विषयं मुने भवान्। विषयः इत्युक्ते देशः। मम देशं मम प्रदेशं प्रति भवान् सम्प्राप्तः। विषयं सम्प्राप्तः इत्युक्ते देशं सम्प्राप्तः। विषयः शब्दस्य अनेके अर्थाः सन्ति। एकः अर्थः देशः इति अस्ति। विषयं सम्प्राप्तः इत्युक्ते देशं सम्प्राप्तः। दर्शनं चैव नास्ति धन्यतरो मम। दर्शनं चैव एतत् प्राप्य मम धन्यतरः अस्ति वा अन्यः इति पृच्छति। इत्युक्ते मत्तः अन्यः धन्यतरः अधिकः धन्यः कश्चित् अस्ति वा इत्युक्ते नास्ति इति वदति। इत्युक्ते अहमेव धन्यतमः इति अर्थः अस्ति अत्र। नास्ति धन्यतरो मम इत्युक्ते अहम् अत्यन्तं धन्योऽस्मि इति अर्थः अस्ति अत्र। किमर्थं? दर्शनं, भवतः दर्शनम् इति कारणं। किमर्थं भवतः दर्शनं? मम देशं मे विषयम् इत्युक्ते मम देशं सम्प्राप्तः भवान् हे मुने इति अर्थः अस्ति। एवम् अग्रे 48 सर्गः पश्यामः कियत् वयं कर्तुं शक्नुमः अद्य। पृष्ट्वा तु कुशलं तत्र परस्परसमागमे कथान्ते सुमतिः वाक्यं व्याजहार। व्याहरति इत्युक्ते वदति। व्याहरति वाक्यं व्याहरति इत्युक्ते वाक्यं वदति। व्याजहार इत्युक्ते व्याहरति। पृष्ट्वा तु कुशलं तत्र परस्पर समागमे, परस्पर मेलने। समागमः इत्युक्ते किं? मेलने। परस्पर इत्युक्ते कयोः? विश्वामित्र सुमति महाराजयोः परस्पर मेलने। पृष्ट्वा तु कुशलं परस्परं कथान्ते किञ्चित् सम्भाषणं तदनन्तरं सुमतिः किं वदति? किं व्याहरति महामुनिं वाक्यम्? इमौ कुमारौ भद्रं ते देवततुल्यपराक्रमौ। इमौ कुमारौ इत्युक्ते यौवनौ सुन्दररूपिणौ इति अर्थः।
देवतुल्य पराक्रमौ, पराक्रमं देवतुल्यमेव दृश्यते। गतिः, गमनं चलनं कथमस्ति इत्युक्ते गज सिंह गति, गज सिंह यथा चलन्ति तथा अस्ति गति। वीरौ शार्दूल वृषभोपमौ, यथा शार्दूल इत्युक्ते टाइगर, वृषभ उपमौ तथा समानौ। पद्मपत्र विशालाक्षौ, सुंदर नेत्रौ अपि। पुनः खड्ग तूण धनुर्धरौ, खड्गं तूणं धनुः धरौ। अश्विनौ, अश्विनौ इत्युक्ते अति सुंदर रूपौ इति अर्थः अस्ति। रूपेण अश्विनौ इव समुपस्थित यौवनौ, यौवन काल समुपस्थितं चेत् यथा वीर सौंदर्यं तत् सर्वं भवति, तथा यदृच्छया इव गां प्राप्तौ देवलोकात् इव अमरौ। अमरौ यथा देवाः, अमराः यथा देवलोकात् गाम् इत्युक्ते भूमिं यथा आगच्छन्ति किल, यदृच्छया आगच्छन्ति किल, इत्युक्ते किमपि कारणं न भवति, यदृच्छया कदाचित् आगच्छन्ति तथा दृश्यते इति आश्चर्यम्। एतत् सर्वम् आश्चर्यं। यदृच्छया इव इत्युक्ते यथा इच्छा, randomly, suddenly they came like that. It's a wonder iti artha. Yadruchaya iva gam praptau devalokat eva sakshat katam padbyam iha, kevalam padabhyam atra katam agachatah iti आश्चर्यं। देवलोकात् विमानेन आगच्छन्ति किल, पद्भ्यां पश्यामश्चेत् पादौ अत्र स्तः इति आश्चर्यं। कथं पद्भ्याम् इह गां देवलोकात् इव अमरौ। इव अत्र इव इत्युक्ते प्रशंसा कथं भवति इति पश्यतु। प्रश्नसमये अपि प्रशंसा आश्चर्यं कथं भवति, संस्कृतभाषायामेव तत् माधुर्यं भवति। कथं पद्भ्याम् इह प्राप्तौ, किमर्थम् अत्र आगतौ। इदानीं पश्यतु, अत्र एतौ किमर्थम् आगतौ इत्युक्ते अति दारुणं भवति किल प्रश्नः, किल, सम्यक् नास्ति तादृशप्रश्नः। किमर्थम् अत्र प्राप्तौ, प्रथमम् आश्चर्यं किमस्ति मनसि, तत् सर्वं व्यक्तीकरणम्। एतदेव भावप्रकटनम् इत्युक्ते एतदेव अस्ति। अस्माकं सरलसंस्कृतं भावप्रकटनं कथं भवति संस्कृते इति अति सुन्दरम् अस्ति रामायणे। किमर्थं प्राप्तौ, कस्य वा एतौ इत्युक्ते एतौ कस्य इति, हे मुने इति वदति। भूषयन्तौ इमं देशं, भूषयन्तौ इत्युक्ते they are decorating this place they came, that is what he is praising. Bhushayantau imam desham ityukte vishayam, same as before. Bhushayantau, as if they are decorating this place. Chandra suryau iva ambaram, yatha chandra suryau akasham bhushayatau, bhushayantau kila. Chandra suryau kim kurutau, कृतवन्तौ इत्युक्ते आकाशमेव भूषयन्तौ, तथा भूषयन्तौ इमं देशं चन्द्रसूर्यौ इव अम्बरम्, आकाशं परस्परेण सदृशौ, उभौ अपि परस्परेण सदृशौ इत्युक्ते रामः इव लक्ष्मणः दृश्यते, लक्ष्मणः इव रामः दृश्यते इति किञ्चित् मुखसदृशं भवति। प्रमाण इंगित चेष्टितैः, इंगितचेष्टितैः अपि प्रमाणेन अपि तथा सदृशमपि दृश्यते इति। यथा चन्द्रसूर्यः अपि कदाचित् सदृशं दृश्यते किल, तथा उत्तमम्, एतत् सुन्दरम् अस्ति एतत् वाक्यं। किमर्थं च नरश्रेष्ठौ सम्प्राप्तौ दुर्गमे पथि, दुर्गमे गन्तुमपि कष्टम् अस्मिन् मार्गे किमर्थं प्राप्तवन्तौ नरश्रेष्ठौ वर आयुधधरौ वीरौ इत्युक्ते श्रेष्ठ आयुधधरौ वीरौ कथम् अत्र प्राप्तौ श्रोतुमिच्छामि। यथा तथं, यथा तथं
तत्त्वतः तत्त्वेन समानार्थकम्। तस्य तद् वचनं श्रुत्वा यथा वृत्तं न्यवेदयत् विश्वामित्र। विश्वामित्र किं करोति? निवेदयति यथा वृत्तं पूर्वं। विश्वामित्र वच श्रुत्वा राजा परमविस्मितः। किं किं वदति इत्युक्ते कथं राक्षसानां संहारः, कथं तयोः बलं कथम् इति रामलक्ष्मणयोः तत् सर्वं वदति। तदानीं विश्वामित्र वच श्रुत्वा राजा परमविस्मितः। अतिथि इत्युक्ते उभौ एतौ अतिथिः अतिथि अतिथयः। अतिथि परमं प्राप्तौ पुत्रौ दशरथस्य तौ पूजयामास विधिवत् सत्कारार्हौ महाबलौ। तथा राजा सुमति किं करोति? पूजयति, सत्कारं करोति तयोः। ततः परमसत्कारं सुमतेः प्राप्य राघवौ उष्य तत्र निशाम् एकां। यदा सत्कारं प्राप्तवन्तः तदा वसति इत्यादिकमपि प्रार्थयन्ति किल राजा अपि। अत्र उत्तमजनाः आगच्छन्ति चेत् किं वदन्ति? किञ्चित् कालं कृपया तिष्ठतु इति वदन्ति किल। ततः उष्य तत्र निशाम् एकाम् इत्युक्ते एकां रात्रिं तत्र उष्य इत्युक्ते निवासं कृत्वा कुत्र गच्छति? ततः मिथिलां गच्छन्ति सर्वे। मिथिलानगरं यत्र जनकः। तां दृष्ट्वा मुनयः सर्वे जनकस्य पुरीं शुभां, मिथिलां नगरां पुरीं शुभां दृष्ट्वा साधु साधु आहा साधु साधु इति प्रशंसन्ते। शंसन्तः मिथिलां समपूजयन् मिथिलां शंसन्तः। मिथिलोपवने तत्र आश्रमं दृश्य राघवः। तत्र मिथिला उपवने, मिथिलानगरे उपवने एकः उपवनं भवति, सुन्दरम् उपवनं भवति। तत्र एकम् आश्रमं दृष्ट्वा राघवः पुराणं निर्जनं रम्यं पृच्छति। कथमस्ति आश्रमम् इत्युक्ते पुराणम् आश्रमं, पुराणः आश्रमः, निर्जनः आश्रमः, रम्यः आश्रमः। तम् आश्रमं पुराणं निर्जनं रम्यं पृच्छति। कं पृच्छति रामः? मुनिपुङ्गवं विश्वामित्रं पृच्छति। इदमाश्रमसङ्काशं किं नु इदं मुनिवर्जितम्। आश्रमसदृशम् अस्ति, परन्तु किमर्थं मुनिवर्जितं? तत्र किमर्थं मुनयः न सन्ति इति पृच्छति। श्रोतुमिच्छामि भगवन् कस्य अयं पूर्वः आश्रमः कस्य इति वदतु भगवन् इति वदति। तच्छ्रुत्वा राघवेण उक्तं वाक्यं वाक्यविशारदः प्रत्युवाच महातेज विश्वामित्रः महामुनिः। हन्तते कथयिष्यामि। हन्तते इत्युक्ते आहा अब्बा ऐ विल् लेट् यु नो इति। तत् इत्युक्ते आनन्देन यथा वदन्ति, हा एतत् अति सुन्दरम् इत्युक्ते मुख्यघटनं पूर्वकाले इति। हन्तते कथयिष्यामि शृणु तत्त्वेन राघवा यस्य एतत् आश्रमपदं शप्तं कोपात् महात्मनः गौतमस्य नरश्रेष्ठा पूर्वमासीत् महात्मनः आश्रमः दिव्यसङ्काशः सुरैरपि सुपूजितः। एतत् गौतमस्य आश्रमं। स चात्र तपः आतिष्ठत् अहल्या सहितः पुरा। अहल्या सहितः पुरा तपः करोति। गौतम अहल्यायाः कथां वदति अग्रे विश्वामित्रः। तत् वयम् अग्रे पश्यामः। 48 सर्गः। अस्मिन् श्लोकसङ्ख्या 13, 14 अथवा 15 इति। अस्तु, मङ्गलश्लोकेन। ॐ
सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। हरि ओम। नमो नमः। धन्यवादः महोदय। नमस्ते। धन्यवादः महोदय। धन्यवादः। धन्यवादः महोदय।